श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डम् अतः सप्तविंशः सर्गः। इत्युक्ता सीतया घोरं राक्षस्य क्रोधमूर्छिताः काश्चिज्जग्मुस्तदा ख्यातुं रावणस्य तरस्विनः। ततः सीतामुपागम्य राक्षस्यो घोरदर्शनाः पुनः पुरुषमेकार्थमनर्थार्थमथाब्रुवन्। अद्येदानीं तवानार्ये सीते पापविनिश्चये राक्षस्यो भक्षयिष्यन्ति मांसमेतद्यथा सुखम्। सीतां ताभिरनार्याभिर्दृष्ट्वा सन्तर्चितां तदा राक्षसी त्रिजटावृद्धा शयाना वाक्यमब्रवीत्। आत्मानं खादथानार्य न सीतां भक्षयिष्यथा जनकस्य सुतामिष्टां स्नुषां दशरथस्य च। स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः राक्षसानामभावाय भर्तुरस्याभवाय च। एवमुक्तास्त्रिजटया राक्षस्यः क्रोधमूर्छिताः सर्वा एवाब्रुवन् भीतास्त्रिजटां तामिदं वचः। कथयस्व त्वया दृष्टः स्वप्नोऽयं कीदृशो निशि। तासां श्रुत्वा तु वचनं राक्षसीनां मुखाच्युतम्। उवच वचनं काले त्रिजटा स्वप्नसंश्रितं गजदन्तमयीं दिव्यां शिबिकामन्तरिक्षगां युक्तां हंससहस्रेण स्वयमास्थाय राघवः। शुक्लमाल्याम्बरधरो लक्ष्मणेन सहागतः स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता। सागरेण परिक्षिप्तं श्वेतं पर्वतमास्थिता रामेण संघता सीता भास्करेण प्रभायथा। राघवश्च मया दृष्टा चतुर्दष्ट्रं महागजम् आरूढः शैलसङ्खासं चचार सह लक्ष्मणः। ततस्तौ नरसार्धूलौ दीप्यमानौ स्वतेजसा शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ। ततस्तस्य नखस्याग्रे ह्याकाशस्तस्य दन्तिनः भर्त्रा परिगृहीतस्य जानकी स्कन्धमाश्रिता। भर्तुरङ्घास्तमुत्पत्य ततः कमललोचना चन्द्रसूर्यौ मया दृष्टा पाणिना परिमार्जति। ततस्ताभ्यां कुमाराभ्यामास्थितः स गजोत्तमः सीतया च विशालाक्ष्या लङ्कायावुपरिस्थितः पाण्डुरर्षभयुक्तेन रथेनाष्टयुजा स्वयम्। इहोपयातः काकुत्स सीतया सह भार्यया लक्ष्मणेन सह भ्रात्रा सीतया सह वीर्यवान्। आरुह्य पुष्पकं दिव्यं विमानं सूर्यसन्निभम् उत्तरां दिशमालोक्य जगाम पुरुषोत्तमः। एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह
भ्रात्रा सीतया सह राघवः न हि रामो महातेजा सख्यो जेतुं सुरासुरैः राक्षसैर्वापि चान्यैर्वा स्वर्गः पापजनैरिव रावणश्च मया दृष्टः क्षितौ तैलसमुक्षितः रक्तवासापि बन्मत्तः करवीरकृतस्रजः विमानात् पुष्पकादध्य रावणः पतितो भुवि कृष्यमाणस्त्रिया दृष्टो मुण्डः कृष्णाम्बरः पुनः ह्रतेन खरयुक्तेन रक्तमाल्यानुलेपनः पिपंस्तैलं हसन्नृत्यन् भ्रान्तचित्ताकुलेन्द्रियः गर्दभेन ययौ शीघ्रं दक्षिणां दिशमास्थितः पुनरेव मया दृष्टो रावणो राक्षसेश्वरः पतितो वाक्चिराराभूमो गर्दभाद्भयमोहितः सहसोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः उन्मत्त इव दिग्वासा दुर्वाक्यं प्रलपन् बहु दुर्गन्धं दुस्सहं घोरं तिमिरं नरकोपमं मलपङ्कं प्रविश्यासु मग्नस्तत्र स रावणः कण्ठे बद्ध्वा दशग्रीवं प्रमदारक्तवासिनी कालीकर्दमलिप्ताङ्गी दिशं यां प्रकर्षति एवं तत्र मया दृष्टः कुम्भकर्णो निशाचरः रावणस्य सुताः सर्वे दृष्टास्थैलसमुक्षिताः वराहेण दशग्रीव सिंसुमारेण चेन्द्रजित् उष्ट्रेण कुम्भकर्णश्च प्रयाता दक्षिणां दिशम् एकस्तत्र मया दृष्टः श्वेतच्छत्रो विभीषणः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः शङ्खदुन्दुभिर्निर्घोषे नृत्यगीतैरलङ्कृतः आरुह्य शैलसङ्खासं मेघस्थनितनिस्वनं चतुर्दन्तं गजं दिव्यमास्ते तत्र विभीषणः चतुर्भिः सचिवैः सार्धं वैहायसमुपस्थितः समाजश्च मया दृष्टो गीतवादित्रनिस्वनः पिबतां रक्तमाल्यानां रक्षसां रक्तवाससां लङ्काचेयं पुरीरम्य सवाजिरतकुञ्जराः सागरे पतिता दृष्टा भग्नगोपुरतोरणा लङ्का दृष्टा मया स्वप्ने रावणेनाभिरक्षिता दग्धा रामस्य दूतेन वानरेण तरस्विना पीत्वा तैलं प्रनृत्ताश्च प्रहसन्त्यो महास्वनाः लङ्कायां भस्मरूक्षायां सर्वा राक्षसस्त्रियः कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवाः रक्तं निवसनं गृह्य प्रविष्टा गोमयह्रदे अपगच्छतनस्यध्वं सीतामाप्नोति राघवः घातयेत्परमाहर्षि युष्मान् सार्धं हि राक्षसैः
प्रियां बहुमतां भार्यां वनवासमनुव्रतां भर्त्सितां तर्जितां वापि नानुमंस्यति राघवः तदलं क्रूरवाक्यैश्च सान्त्वमेवाभिधीयताम् अभियाचामवैदेहि मे तद्धि मम रोचते यस्यामेवं विधः स्वप्नो दुःखितायां प्रधृष्यते सा दुःखैर्विविधैर्मुक्ता प्रियं प्राप्नोत्यनुत्तमम् भर्त्सितामपि याचध्वं राक्षस्यः किं विवक्षया राघवाद्धिभयं घोरं राक्षसानामुपस्थितं प्रणिपातप्रसन्ना हि मैथिली जनकात्मजा अलमेषा परित्रातुं राक्षस्यो महतो भयात् अपि चास्या विशालाक्ष्या न किञ्चिदुपलक्ष्ये विरूपमपि चाङ्गेषु सुसूक्ष्ममपि लक्षणं छाया वैगुण्यमात्रं तु सङ्ख्ये दुःखमुपस्थितम् अदुःखार्हामिमां देवीं वैहायसमुपस्थिताम् अर्थसिद्धिं तु वैदेह्याः पश्याम्यहमुपस्थितां राक्षसेन्द्रविनाशं च विजयं राघवस्य च निमित्तभूतमेतत्तु श्रोतुमस्या महत्प्रियं दृश्यते च स्फुरच्चक्षुः पद्मपत्रमिवायतम् ईशच्छ हृषितो वास्य दक्षिणाया ह्यदक्षिणः अकस्मादेव वैदेह्या बाहुरेकः प्रकम्पते करेणुहस्तप्रतिम सव्यश्चोरुरनुत्तमः वेपमानः सूचयति राघवं पुरतः स्थितं पक्षी च शाखानिलयं प्रविष्टः पुनः पुनश्चोत्तमसान्त्ववादी सुस्वागतां वाचमुदीरयानः पुनः पुनश्चोदयतीव हृष्टः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे 27 सर्गः।